नहीं पता बर्थडे क्या होता है। हमने कहा भैया हम तो पहली पहली बार शहर का मुंह देखे हैं, गांव के रहने वाले आदमी, ये बर्थडे क्या होता है क्या जाने हम। तो महाराज देखना चाहोगे क्या? हमने कहा भैया दिखा देते तो आखिर हम भी जान लेते बर्थडे क्या होता है। तो उन्होंने कहा महाराज देख लो तुम भी। तो वही साहब था, कोई केक किसी के मुख में पोत रहा है, किसी के नाक में घुस रहा है, किसी के पीठ पर लग रहा है, किसी के कुछ लग रहा है। फिर उसमें सब तालियां बजाते हैं, बजाते हैं ना साहब? हाँ, तालियां बजाते हैं। तालियां बजा रहे थे सब लोग, अंग्रेजी में कुछ बोल रहे थे। क्या बोलते हैं उसमें? हैप्पी बर्थडे टू you या जो भी कहते हैं वो साहब, हमको अंग्रेजी ज्यादा आती नहीं। तो सब लोग ताली बजा रहे थे और अपना खुशियां जाहिर कर रहे थे। उसमें एक बूढ़ी अम्मा थी, वो भी ताली बजा रही थी, वो भी खुशियां जाहिर कर रही थी। कह क्या रही थी बताएं साहब? जोर जोर ताली वो भी बजा रही थी। कह क्या रही है? हिप्पे हिप्पे दे दे, हिप्पे हिप्पे दे दे। तो हमने कहा भैया सब लोग हैप्पी बर्थडे टू you कह रहे हैं, ये माता जी जो हेपे हेपे दे दे कह रहे हैं, इसका क्या मतलब? ये तो नहीं हम समझ पाए हैं? तो उन्होंने कहा महाराज जी तोरी तरह गांव में से आई हैं? तुम्हारी तरह ये भी गांव से आई है, इनको पढ़ने लिखने का कुछ पता है ही नहीं है साहब, स्कूल का मुंह देखा नहीं है, अंगूठा लगाने की अकल है नहीं, तो कैसे हैप्पी बर्थडे टू you करे? तो इसलिए कह रही हेपे हेपे दे दे। बनी नहीं रहा इनसे करते। जैसे कभी कभी बच्चों के कठिन नाम रख उठते हैं अंग्रेजी में, तो माता नहीं कह पाती साहब, है ना, जो कम पढ़ी लिखी नहीं कह पाती, तो हेपे हेपे दे दे कर। हम कहा भैया तुम्हारा यही बर्थडे है? कहे, हाँ ऐसे तो होता महाराज। तो हमने कहा क्या बात है साहब, जन्मदिन मनाते घर में, दीप होता, बच्चे के उज्जवल भविष्य के लिए प्रार्थना की जाती, सब लोग जो है आहुति देते, उसके बाद बच्चे को आशीर्वाद लेने के लिए माता के पास भेजा जाता। बूढ़ी अम्मा अंग्रेजी में कुछ नहीं पढ़ सकती थी साहब, हैप्पी बर्थडे टू you नहीं कह सकती थी, संस्कृत का कोई श्लोक नहीं बोल सकती थी, कोई रामायण की चौपाई नहीं पढ़ सकती थी, लेकिन जैसे बूढ़ी माता जी का बच्चा पाँव रखता, चरण छूता, वैसे बूढ़ी अम्मा खूब प्रसन्न हो जाती, झट से बच्चे को गोदी में उठा लेती और नाच उठती, कहती हमारे भाई, हमारा बच्चा खूब बड़ा के हो जाए, हमारे बाबू खूब बड़ा के हो जाए। अब बताओ इसमें आशीर्वाद छुपा छुपा है कि हेपे हेपे दे दे में आशीर्वाद छुपा है? क्या हमारी संस्कृति है, क्या पढ़ा लिखा, क्या अनपढ़, सब लोग इसमें कितने अच्छे से शामिल हो सकते हैं। इसलिए बच्चों के जन्मदिन मनाएं, जन्मदिन मनाएं, बर्थडे नहीं। तो आइए, जिन भाई बहनों का जन्मदिन है उनके दीर्घ जीवन उज्जवल भविष्य के लिए, जिनका विवाह दिन भी हो उन सभी के सुखी दाम्पत्य जीवन के लिए, कुछ लोग करते भी हैं, और ॐ जो अस्वस्थ हैं उन सभी के उत्तम स्वास्थ्य के लिए। सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जय इदं नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जय इदं नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जय इदं नमः। देव दक्षिणा पूर्णाहुति। प्रत्येक पाली में पूर्णाहुति चलेगी। जो भाई बहन गरी का गोला लाए हैं उसको काट ले, सुराख कर ले, नहीं दगेगा, ठीक है ना? अगर सुराख नहीं किया है तो कर लेना है, हो गया है तो बड़ी अच्छी बात है। सुपारी वो गरी गोला नहीं तो हवन सामग्री लेकर के खड़े हो जाए। परमात्मा अपने आप में परिपूर्ण है। हम सभी की मनोकामनाएं, श्रेष्ठ भावनाएं भगवान पूर्ण करें। हमारा जीवन पूर्णता की ओर अग्रसर हो, हमारा जीवन पूर्णता की ओर अग्रसर हो, इस भाव से पूर्णाहुति। और पालियां भी होगी, चिंता मत करना साहब। अभी और पालियां होंगी, आप हर सबको पाली में पूर्णाहुति होगी, हर पाली में पूर्णाहुति होगी। इसलिए सभी धक्का मुक्की न करें, सब भाई बहन बैठे रहें। पहले जो भाई बहनों ने यज्ञ कर लिया वो स्थान खाली करेंगे तो अगले भाई बहन प्रवेश करेंगे। ओम पूर्णमदः पूर्णमिदं पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय। पूर्णाय पूर्णमेवावशिष्यते। ॐ पूर्णादर्वे परापश पूर्णा पुनरापत वस्नेव विक्रीणावहै समत्वं सर्वतो स्वाहा। ॐ सर्वं वै पूर्णग्वं स्वाहा। ॐ सर्वं वै पूर्णग्वं स्वाहा। ॐ सर्वं वै पूर्णग्वं स्वाहा। अब जो हवन कर चुके हैं वो आराम से बाहर आ जाएं और जो नए यज्ञ करता है भाई बहन वो यज्ञशाला में प्रवेश करेंगे। बाकी संदेश दीदी बता रहे हैं। सभी को पूर्णाहुति नहीं करना है। पहली पारी में पूर्णाहुति इसलिए करा दी गई कि आखिरी में मतलब काफी भीड़ हो जाती है। दूसरी पारी बैठेगी और लोग आएंगे तो तीसरी भी बैठेगी, इसलिए अभी सभी को पूर्णाहुति नहीं करना है। जिन भाई बहनों और बच्चों ने यज्ञ कर लिया है, कृपया वो अपना स्थान छोड़ दें और प्रतीक्षालय में बैठे और जिन्होंने यज्ञ नहीं किया है वो कृपया यज्ञ कुंड के आसपास अपना स्थान ग्रहण करके कुंड पर उतने ही भाई बहन बैठे हैं जितने लोग आसानी से बैठ सकते हैं। अब देर नहीं लगेगी, अब 5-5, 7-7 मिनट में पालियां होंगी, इसलिए धक्का मुक्की बिल्कुल न करें। जितने लोग आसानी से बैठ सकते हैं उतने भाई बहन बैठे। अब हर पाली में पूर्णाहुति होगी, जो लोग बैठे रहेंगे कुंडों पर वो पूर्णाहुति कर लिया करेंगे, बाकी लोग अभी पूर्णाहुति नहीं करेंगे। आइए, जितने लोग आसानी से बैठ सकते हैं बैठे। होता है सारे विश्व का कल्याण यज्ञ से। कोई भाई बहन जाएंगे नहीं, भगवान को प्रणाम करेंगे। जैसे एक दो विश्व का कल्याण यज्ञ से जल्दी प्रसन्न होते हैं भगवान यज्ञ से। प्रसन्न होते हैं भगवान यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। ऋषियों ने वो जमाना है स्थान यज्ञ का। ऋषियों ने वो जमाना है स्थान यज्ञ का। भगवान का यह यज्ञ है भगवान यज्ञ का। भगवान का यह यज्ञ है भगवान यज्ञ का। भगवान का यह यज्ञ है भगवान यज्ञ का। आता है देवलोक में इंसान यज्ञ से। आता है देवलोक में इंसान यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। होता है सारे विश्व का कल्याण यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। जो कुछ भी डाल यज्ञ में खाते हैं अग्निदेव। जो कुछ भी डालो यज्ञ में खाते हैं अग्निदेव। यज्ञ के बदले सौ सौ मिलाते हैं अग्निदेव। यज्ञ के बदले सौ सौ मिलाते हैं अग्निदेव। यज्ञ के बदले सौ सौ मिलाते हैं अग्निदेव। पैदा अनाज करते हैं भगवान यज्ञ से। पैदा अनाज करते हैं भगवान यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। होता है सारे विश्व का कल्याण यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। जल्दी प्रसन्न होते हैं भगवान यज्ञ से। बोलिए भगवान की। बैठ जाए, शांति बनाए रखें, बैठ जाए। आज 5-5, 7-7 मिनट में पालियां खाली होंगी। इस पाली के बाद और एक दो पाली हो जाए तब संस्कार होंगे, क्योंकि थोड़ा सा गर्मी अधिक है ना, राहत लोगों को मिल जाए तब करेंगे। जिन भाई बहनों ने यज्ञ कर लिया है, साहित्य स्टॉल लगा है, वहाँ अवलोकन करें, अपनी पसंद का साहित्य ले। को देना चढ़ाना है तो अन्नदान काउंटर पर आप जमा करके रसीद प्राप्त करें, नहीं दान पात्र में डालें या माता जी के पास आप चढ़ा सकते हैं। आइए, सबका सामूहिक पवित्रीकरण, जो भाई बहन बैठे हैं इनका सामूहिक पवित्रीकरण होगा। ओम। जिन भाई बहनों और बच्चों को मंत्र दीक्षा लेनी है। कृपया वह सेट उपलब्ध कर लें। सेट साहित्य स्टॉल पर सामने मिलना है। सेट की कीमत जो भी हो उसका आधा रेट आपको लग जाएगा और ये दीक्षा सेट आपसे हम अपने घर पर लेकर जाएंगे। दीक्षा के लिए जो भी भाई बहन नाम लिखाए हैं दीक्षा सेट लेकर के देव मंच की तरफ रहेंगे। दीक्षा संस्कार जब संपन्न होगा, आइए सामूहिक पवित्रीकरण। ओम पवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः। ओम पुनात् पुण्डरीकाक्षः पुनात् पुण्डरीकाक्षः पुनातु। ध्यान देंगे जो चंदन धारणम, चंदन तिलक लगा जो हमारे प्रतिनिधि अभी ग्रंथि बंधन करके पूजन किए थे, अब उनकी ग्रंथि खोल दो, आराम से वो चलते रहें। दोनों लोग खींचातानी करते हुए चल रहे हैं। आइए चंदन धारण करें, अपने को श्रेष्ठ बनाएं। श्रेष्ठ कार्य श्रेष्ठ बन के करना चाहिए। तो रोली अनामिका उंगली में सभी भाई बहन लगा लें और एक दूसरे को तिलक करें। ओम चंदनस्य महत्पूर्णं पवित्रं पापनाशनम् आपदामहर्ति नित्यं लक्ष्मी तिष्ठति सर्वदा, लक्ष्मी तिष्ठति सर्वदा। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वजा मंगलम पुंडरीकाक्षो मंगलाय तनोहरि। रक्षा सूत्र कलावा आपकी पूजा के थाली में है। सहयोग से जो बांधना चाहे सो बांध लें। सुहागिन बहने बाएं हाथ में, बाकी शेष भाई बहन सब दाहिने हाथ में बांधेंगे। एक दूसरे को सहयोग से बांधें, तोड़ करके दे दें और सहयोग से बांध दें। ओम व्रतेन दीक्षामाप्नोति, दीक्षयाप्नोति दक्षिणाम, दक्षिणाम श्रद्धामाप्नोति, श्रद्धया सत्यमाप्यते। ओमेन बद्धो बली राजा दानवेन्द्रो महाबलः, तेन त्वां प्रतिबध्नामि रक्षे माचल माचल। जो भाई बहन रक्षा सूत्र नहीं बांधे वो चाहे तो बांध ले, बाकी कोई बांधने की सबके लिए बहुत आवश्यकता नहीं है। आप इसको व्रत के रूप में भी ले सकते हैं। कल आपको इसके संबंध में बतलाया गया था। जिन्होंने नहीं बांधा, मन है बांधने का, हाथ में नहीं बंधा है तो चाहे तो बांध सकते हैं। चलिए हाथ जोड़ करके भगवत सत्ता को प्रणाम करें, तत्पश्चात हम वाला जोड़ दो, बहुत लोग नहीं बांध पाए, बांध जाने। ॐ व्रतेन दीक्षामाप्नोति, दीक्षयाप्नोति दक्षिणां, दक्षिणां श्रद्धामाप्नोति, श्रद्धया सत्यमाप्यते। बस हाथ जोड़ करके प्रणाम करें। ओम ओम। जी। मंत्र दीक्षा के जो नाम आए हैं वो कृपया अपने सभी लोग जो है अपने नाम सुने और दीक्षा सेट लेकर आगे के क्रम में यहाँ पर जहाँ ये लाइव चल रहा है, कैमरा वाले भैया हैं, यहाँ पर आके बैठना है आपको। तो मैं नाम बोल रही हूँ, कृपया आप लोग सुनिए। आबा भदौरिया महावीर नगर से, राधिका राठौर महावीर नगर से, शालू भदौरिया वाटरवर्क से, अर्जुन भदौरिया वाटरवर्क्स, रश्मि भदौरिया वाटरवर्क्स, दिव्यता भदौरिया, प्रखर दुबे, राजू सोनी, यशवीर सिंह रेलवे क्रॉसिंग पर, रेखा श्रीवास्तव इंदौर से, अंश सिंह तोमर, राघव शर्मा, आर्या जादौन, सोनाली अग्रवाल, नंदिनी शर्मा, क्षमा बघेल, गुड्डी भदौरिया, राधा श्रीवास्तव और सुषमा श्रीवास्तव, गुड्डी गोस्वामी, ये सब लोग जो हैं कृपया साहित्य स्टॉल से मंत्र दीक्षा लेकर आगे आकर बैठ जाएं। धन्यवाद भाई साहब। दीक्षा सेट लेकर के कृपया अविलंब पधारे। आइए हाथ जोड़ करके सभी भाई बहन, सभी याजक एक भगवान को नमन करें। ॐ नमो अनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोरुहाय सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः, सहस्रकोटि युगधारिणे नमः। महामंत्र गायत्री मंत्राहुति। अब हवन सामग्री लेकर के स्वाहा के साथ एक भगवान को समर्पित करें। भाव करें कि भगवान को भोजन करा दें। इस भावना के साथ बोले भगवान की जय। वेद भगवान की जय। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रै इदं नमः। अनिष्ट निवारणार्थम अभिष्ट संवर्धनार्थम आहुति। अनिष्ट के निवारण व अभिष्ट के संवर्धन के लिए भगवान शिव के रुद्र रूप का ध्यान करते हुए एक आहुति भावपूर्वक समर्पित करें। ॐ पञ्चवक्त्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। इदं रुद्राय इदं नमः। दुर्गा गायत्री मंत्राहुति। संगठन शक्ति की देवी माँ दुर्गा का ध्यान करें। हम सब में एकता व समता के भाव जागृत करें। ॐ गिरिजाय विद्महे शिवप्रियाय धीमहि तन्नो दुर्गा प्रचोदयात् स्वाहा। इदं दुर्गाय इदं नमः। नवग्रह शांति आहुति। कोई ग्रह किसी के प्रतिकूल हो तो ग्रह की शांति के लिए एक आहुति भावपूर्वक यज्ञ भगवान को समर्पित है। ॐ ब्रह्मा मुरारी त्रिपुरान्तिकारी भानु शची भौम सुतौ बुधश्च गुरुश्च शुक्रः शनि राहु केतवः सर्वे ग्रहाः शान्तिकराः भवन्तु स्वाहा। इदं नवग्रहादेवताभ्यो इदं नमः। गुरु गायत्री मंत्राहुति। सतगुरुदेव माता जी का संरक्षण हम बच्चों को सदैव प्राप्त होता रहे। श्रेष्ठ मार्ग पर हम सबके कदम निरंतर आगे बढ़ते रहे। ॐ प्रखर प्रज्ञाय विद्महे महाकालाय धीमहि तन्नो श्रीरामः प्रचोदयात् स्वाहा। इदं महाकालाय इदं नमः। ॐ सजल श्रद्धाय विद्महे महाशक्ते धीमहि तन्नो भगवती प्रचोदयात् स्वाहा। इदं महाशक्ते इदं नमः। सूर्य गायत्री मंत्राहुति। भगवान सूर्य सत्ता देवता के विधान लाभ हम सभी बच्चों को प्राप्त हो, इस भाव के साथ आइए भगवान सूर्य सत्ता देवता का ध्यान करते हुए एक आहुति समर्पित। ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात् स्वाहा। इदं सूर्याय इदं नमः। अब पितरों की शांति सदगति के लिए भावपूर्वक यम गायत्री मंत्र से तीन आहुतियां यज्ञ भगवान को समर्पित करें। ॐ सूर्यपुत्राय विद्महे महाकालाय धीमहि तन्नो यमः प्रचोदयात् स्वाहा। इदं यमाय इदं नमः। ॐ सूर्यपुत्राय विद्महे महाकालाय धीमहि तन्नो यमः प्रचोदयात् स्वाहा। इदं यमाय इदं नमः। ॐ सूर्यपुत्राय विद्महे महाकालाय धीमहि तन्नो यमः प्रचोदयात् स्वाहा। इदं यमाय इदं नमः। महामृत्युंजय मंत्राहुति। मानव मात्र प्राणी मात्र के कल्याण के लिए हर घर परिवार में सुख शांति व समृद्धि के लिए जिन भाई बहनों का जन्मदिन हो उनके दीर्घ जीवन व उज्जवल भविष्य के लिए, जो अस्वस्थ हैं उन सभी के उत्तम स्वास्थ्य के लिए व इस देव परिवार से जुड़े हुए सभी भाई बहनों के मंगलमय जीवन व उज्जवल भविष्य की कामना के साथ ये आहुति यज्ञ भगवान को समर्पित करेंगे। उसके पूर्व 2 मिनट रुक जाए उधर थोड़ा सा हमारे मीडिया के भाई लोग आए हैं। बोले यज्ञ भगवान की जय। महाकाल की जय। भगवान भोलेनाथ की जय। त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युञ्जय इदं नमः। ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युञ्जय इदं नमः। आ जाइए। सूरज गौड़ और राजू गौड़ जी का भी जन्मदिन है। इनके दीर्घ जीवन में भविष्य के लिए भावपूर्वक आहुति यज्ञ भगवान को समर्पित किया जाए। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता स्वाहा। इदं महामृत्युञ्जय इदं नमः। देव दक्षिणा पूर्णाहुति। परमात्मा अपने आप में परिपूर्ण है। हम सबकी श्रेष्ठ भावनाएं मनोकामनाएं पूर्ण हो, इस भाव से पूर्णाहुति के लिए प्रत्येक कुंड के सभी याजक हाथ में हवन सामग्री, सुपारी, गरीब गोला जैसी व्यवस्था है, आप लेकर के खड़े हो जाएंगे। गरीब गोला काटा नहीं होगा तो काट लेंगे, बिना काटे गरीब गोला नहीं डालेंगे, इसका ध्यान रखेंगे। सब भाई बहन बैठे रहेंगे, केवल जो कुंड पर हैं वही लोग पूर्णाहुति करेंगे। सब भाई बहन कुंड में जो हवन सामग्री लेकर के अभी तक आहुतियां दे रहे थे, वो भाई बहन खड़े हो जाएं, पूर्णाहुति करें। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ पुनादर्भि परापतसु पूर्णा पुनरापत वस्नेव विक्रीणा वहै समजुगं सत्कृतो स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा।